आजच्या व्हिडिओमध्ये आपण दिवसाची मंगलमय सुरुवात करण्याकरिता प्रातस्मरणम या स्तोत्राचं अर्थात प्रातस्मरणीय असणाऱ्या श्लोकांचं पठन आजच्या व्हिडिओमध्ये आपण करणार आहोत ओ उत्तिष्ठोतिष्ठ उत्तिष्ट हे रंब उत्तिष्ठ ब्रह्मनस्पते सर्वदा सर्वतः सर्व विघ्नान् मां पाहि विघ्नप आयुरारोग्यमैश्वर्यं मां प्रदाय स्वभक्तिमत् स्वेक्षणाशक्तिराद्या ते दक्षिणा पातु मां सदा प्रातस्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यम् सुरनायकवृन्दवन्द्यम् प्रातरणमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं दधानम् विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं गनविभुं वरकुञ्जरास्यम् ज्ञानकाननविनाशनहव्यत्साहवर्धनमहं सुतमीश्वरस्य कराग्रे सत्प्रभा बुद्धि कमला करम करमूले मयूरेश प्रभाते करदर्शनं ज्ञानरूपवराहस्य पत्नी सर्वाधारे धरे नौमि पादस्पर्शं क्षमस्व मे तारश्रीनर्मदा दुर्वा मयूरेश धीरदास्यमयूरेश दुःस्वप्नहर पाहि महाकाय वक्रतुण्डमहाकाय समप्रभ निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा गणनाथ सरस्वती रविशुक्रबृहस्पतिं पञ्चैतानि स्मरन् नित्यं वेदवाणी प्रवृत्तये विनायकं गुरुं भानुं ब्रह्मा विष्णुमहेश्वरान् सरस्वतीं प्रणौ सर्वकार्यार्थसिद्धये अभीप्सितार्थसिद्ध्यर्थम् पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः गजानन गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे नमस्तस्मै गणेशाय यत्कण्ठः पुष्करायते यदा भोगधनध्वान्तो नीलकण्ठस्य ताण्डवे कार्यं मे सिद्धिमायातु प्रसन्ने त्वयि धातरि विघ्नानि नाशनायान्तु सर्वाणि सुरनायक नमस्ते विघ्नसंहर्त्रे नमस्ते ईप्सितप्रदा नमस्ते देवदेवेश नमस्ते गणनायक इति श्रीप्रातस्मरणं पुण्डलिकावरदा हरिविठल श्रीदानदेव तुकारं कण्ढरिनाथ भगवान् की जय महाराज की जय वरद विनायक भगवान की जय